या श्रीस्वयं सुकृतिनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवानि सर्वेषु देवसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषे न ज्ञायसे हरिहरादिभिरप्यपारा।